ಶ್ರೀ ಸೂರ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಓಂ ಅರುಣಾಯ ನಮಃ ಓಂ ಶರಣ್ಯಾಯ ನಮಃ ಓಂ ಕರುಣಾರಸ ಸಿಂಧುವೇ ನಮಃ ಓಂ ಅಸಮಾನ ಬಲಾಯ ನಮಃ ಓಂ ರಕ್ಷಕಾಯ ನಮಃ ಓಂ ಆದಿತ್ಯಾಯ ನಮಃ ಓಂ ಆದಿಭೂತಾಯ ನಮಃ ಓಂ ಅಖಿಲಗಮ ವೇದಿನೇ ನಮಃ ಓಂ ಅಚ್ಯುತಾಯ ನಮಃ ಓಂ ಅಕಿಲಗ್ನಾ ನಮಃ ॐ अनन्ताय नमः ॐ इनाय नमः ॐ विश्वरूपाय नमः ॐ यज्याय नमः ॐ ॐ इय नमः ॐ भानुवे नमः ॐ इन्दिरामन्दिराय नमः ॐ वन्दनीयाय नमः ॐ ईशाय नमः ॐ सुप्रसन्नाय नमः ॐ सुशीलाय नमः ॐ सुवर्चसे नमः ॐ वसुप्रदाय नमः ॐ वसवे नमः ॐ वासुदेवाय नमः ॐ उज्ज्वलाय नमः ॐ उग्ररूपाय नमः ॐ ऊर्ध्वगाय नमः ॐ विवस्वते नमः ॐ उद्यत्किरणजालाय नमः ॐ हृषीकेशाय नमः ॐ ॐज्वश्वलाय नमः ॐ वीर्याय नमः ॐ निर्जराय नमः ॐ जयाय नमः ॐ ऊरुद्वया भावरूपाय नमः ॐ युक्तसारथिय नमः ॐ ऋषिवन्द्याय नमः ॐ रुग्रत्रे वृक्षचक्राय नमः ॐ ऋजुस्वभावचित्ताय नमः ॐ नित्यस्तुत्याय नमः ॐ ऋकारमातृकावर्णरूपाय नमः ॐ उज्ज्वलतेजसे नमः ॐ वृक्षादिनाथमित्राय नमः ॐ पुष्कराय नमः ॐ लुप्तदन्ताय नमः ॐ शान्ताय नमः ॐ कान्तिदाय नमः ॐ घनाय नमः ॐ कनकभूषाय नमः ॐ खद्योताय नमः ॐ लोनिताखखिलदैत्याय नमः ॐ सत्यानन्दस्वरूपिणे नमः ॐ अपवर्गदाय नमः ॐ आर्तशरण्याय नमः ॐ एकाकिने नमः ॐ भागवते नमः ॐ सृष्टिस्थित्यन्तरकारिणे नमः ॐ गुणात्मने नमः ॐ गृणीभृते नमः ॐ बृहते नमः ॐ ऐश्वर्यदाय नमः ॐ शर्वाय नमः ॐ हरिदश्वाय नमः ॐ शौरये नमः ॐ दशदिक्सम्प्रकाशाय नमः ॐ भक्तिवश्याय नमः ॐ उम ओजस्कराय नमः ॐ जयिने नमः ॐ जगदानन्दहेतवे नमः ॐ जन्म जन्ममृत्युजराव्याधिवर्जिताय नमः ॐ ॐन्नत्यपदसञ्चाररतस्थाय नमः ॐ असुरारये नमः ॐ कमनीयकराय नमः ॐ अब्जवल्लभाय नमः ॐ अन्तर्बहिर्प्रकाशाय नमः ॐ अचिन्त्याय नमः ॐ आत्मरूपिणे नमः ॐ अच्युताय नमः ॐ अमरेशाय नमः ॐ परस्मै ज्योतिषे नमः ॐ अहस्कराय नमः ॐ रवये नमः ॐ हरये नमः ॐ परमात्मने नमः ॐ तरुण्याय नमः ॐ वरेण्याय नमः ॐ ग्रहाणां पतये नमः ॐ भास्कराय नमः ॐ आदिमध्यन्तरहिताय नमः ॐ सौख्यप्रदाय नमः ॐ सकलजगतां पतये नमः ॐ सूर्याय नमः ॐ कवये नमः ॐ नारायणाय नमः ॐ परेशाय नमः ॐ तेजोरूपाय नमः ॐ हिरण्यगर्भाय नमः ॐ ह्रीं सम्पत्कराय नमः ॐ ऐं इष्टार्तदाय नमः ॐ आशुप्रसन्नाय नमः ॐ श्रीमते नमः ॐ श्रेयसे नमः ॐ भक्तकोटिसौख्यप्रदायिने नमः ॐ निखिलागमवेद्याय नमः ॐ नित्यानन्दाय नमः ॐ सूर्यनारायणस्वामिने नमः इति श्रीसूर्या अष्टोत्तरशतनामावली सम्पूर्णम्